प्रभुसम्मितोक्तिगम्यं परमशिवोत्सङ्गतुङ्गपर्यङ्कं तेजः किञ्चन दिव्यं पुरतो मे भवतु पुण्ड्रकोदण्डं मधुरिमभरितशरासं मकरन्दं स्यन्दिमार्गुणोदारं कैरविणीवीटचूडं कैवल्यायास्तु किञ्चन महो नः अक्षुद्रमीक्षुचापं परोक्षमवलग्नसीमनित्यक्षं क्षपयन्तु नः क्षेमेतरमुक्षरतः प्रेमपक्ष्मलं तेजः भृङ्गरुचिसङ्गरकारपाङ्गं शृङ्गारतुङ्गमरुणाङ्गं मङ्गलमभङ्गुरं मे घटयतु गङ्गाधराङ्गसङ्गिमः प्रपदजितकूर्ममूर्मिळकरुणं भर्मरुचिनिर्मदनदेहं श्रुतिमर्मवर्मशम्भोः किञ्चन नर्म मम शर्म निर्मातु कालकुटिलालकावळी कन्दळविजिताळि विधृतमणिवाळी मिळतु हृदि पुलिनजघनं बहुळीतगळघरळकेलि किञ्चन महो नः कुङ्कुमतिलकितपाला कुरुविन्दच्चायपाटलदुकूला करुणापयोधिवेला काचन चित्ते च कास्तु मे लीला पुष्पान्धयरुचिवेण्यः पुलिनाभोगत्रपाकरश्रोण्यः जीयासुरिक्षुपाण्यः काश्चन कामारिकेलिसाक्षिण्यः तपनीयांशुकबांसि द्राक्षामाधुर्यनास्तिकवचांसि कतिचन शुचं महांसि क्षपयन्तु कपालितोषितमनांसि असितकचमायताक्षं कुसुमशरं कूलमुद्वह कृपार्द्रम् आदिमरसाधिदैवतम् अन्तःकलये हराङ्कवासिमहः।